श्री दुर्गायै नमः। श्री दुर्गा सप्तशते अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरंगिताक्षे धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखै रहमित्येव विभावये भवाने। ॐ ऋषिर्वाच चण्डे च निहते दैत्ये मर्णे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः। चण्डे च निहते दैत्ये मर्णे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः। ततः कोपपराधीना चेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। ततः कोपपराधीना चेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधः कम्बूनां चतुराशीतिर्निर्यान्तु स्वबलैर्वृताः। अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधः कम्बूनां चतुराशीतिर्निर्यान्तु स्वबलैर्वृताः। कोटिवीर्याणि पञ्चाशदशुराणां कुलानि वै शतं कुलानि धम्राणां निर्गच्छन्तु ममाज्ञया। कोटिवीर्याणि पञ्चाशदशुराणां कुलानि वै शतं कुलानि धम्राणां निर्गच्छन्तु ममाज्ञया। कालका दौर्हृदा मौर्याः कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु अज्ञया त्वरिता मम। कालका दौर्हृदा मौर्याः कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु अज्ञया त्वरिता मम। इत्यज्ञाप्यासुरपतेः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। इत्यज्ञाप्यासुरपतेः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणि गगनान्तरम्। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणि गगनान्तरम्। ततः सिंहो महानादमतेव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत्। ततः सिंहो महानादमतेव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत्। धनुर्ज्या सिंह घण्टानां नादा पूरित दिङ्मुखा निनादैर्भीषणैः काले जिज्ञे विस्तारितानना। धनुर्ज्या सिंह घण्टानां
नादा पूरित दिङ्मुखा निनादैर्भीषणैः काले जिज्ञे विस्तारितानना तं निनादमुपाश्रुत्य दैत्यस्यन्येश्च चतुर्दिशं देवै सिंहस्तथा काले सरोषै परिवारिता तं निनादमुपाश्रुत्य दैत्यस्यन्येश्च चतुर्दिशं देवै सिंहस्तथा काले सरोषै परिवारिता एतस्मिन्नन्तरे भूप विनाशाय सुराद्विषां भवायामरसिंहानां मतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूप विनाशाय सुराद्विषां भवायामरसिंहानां मतिवीर्यबलान्विताः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य तद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तेरचुरान्योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तेरचुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलो आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलो आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरे वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा माहेश्वरे वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारे शक्तिहस्ता च मयूरवरवाहना युद्धमव्याययौ दैत्यानम्बिका गुहरूपिणी कौमारे शक्तिहस्ता च मयूरवरवाहना युद्धमव्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवे शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारङ्खड्गहस्ताभ्युपाययौ तथैव वैष्णवे शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारङ्खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपं या बिभ्रतो हरेः शक्तिसाप्याययौ तत्र वाराहिं बिभ्रते तनुं यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिसाप्याययौ तत्र वाराहिं बिभ्रते तनुं नारसिंहे नृसिंहस्य बिभ्रते सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतेः नारसिंहे नृसिंहस्य बिभ्रते सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतेः वज्रहस्ता तथैवेन्द्रे गजराजोपरि स्थिता प्राप्ता सहस्रनयना
यथा शक्रस्तथैव च वज्रहस्ता तथैवेन्द्रे गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव च ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्र मम प्रीत्याह चण्डिकाम् ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्र मम प्रीत्याह चण्डिकाम् ततो देवेशरे रात्तो विनिष्क्रान्ता ते भीषणा चण्डिका शक्तिरत्युग्रा शिवा सत निदादिने ततो देवेशरे रात्तो विनिष्क्रान्ता ते भीषणा चण्डिका शक्तिरत्युग्रा शिवा सत निनादिने सा चाह दुम्र जटिला मीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनि शुम्भयोः सा चाह दुम्र जटिला मीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनि शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चन्ये दानवास्तत्र युद्धाय समुपस्थितः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चन्ये दानवास्तत्र युद्धाय समुपस्थितः त्रैलोक्यमिन्द्रो लभतां देवः सन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत त्रैलोक्यमिन्द्रो लभतां देवः सन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बलावले पादथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवः पिशितेन वः बलावले पादथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवः पिशितेन वः यतो नियुक्तो दात्येन तया दिव्या शिवः स्वयं शिवदूतेति लोकेऽस्मिंस्ततः साख्यातिमागता यतो नियुक्तो दात्येन तया दिव्या शिवः स्वयं शिवदूतेति लोकेऽस्मिंस्ततः साख्यातिमागता तेपे श्रुत्वा वचो देव्याः सर्वाख्यातं महासुरः अमर्षापूरिता जग्मुर्यत्र कात्यायने स्थिता तेपे श्रुत्वा वचो देव्याः सर्वाख्यातं महासुरः अमर्षापूरिता जग्मुर्यत्र कात्यायने स्थिता ततः प्रथममेवाग्रे शरसृष्टिवृष्टिभिः ववर्षो रुद्धतामर्षास्तां देवी मम रारयः ततः प्रथममेवाग्रे शरसृष्टिवृष्टिभिः ववर्षो रुद्धतामर्षास्तां देवी मम रारयः सा च तान् प्रतिहान् बाणान् छूलशक्ते परश्वदान् चिच्छेदलीलयाद्मात धनुर्मुक्तर्महेशुभिः सा च तान् प्रतिहान् बाणान् छूलशक्ते परश्वदान् चिच्छेदलीलयाद्मात धनुर्मुक्तर्महेशुभिः तस्याग्रतस्तथा काले शूलपात विदारितान् खट्वङ्गपोतितांश्चारिन्
कुर्वते व्यचरत्तदा तस्याग्रतस्तथा काले शूलपातविदारिताम् खट्वंगपोतितांश्चारेन् कुर्वते व्यचरत्तदा कमण्डलो जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्मधावते कमण्डलो जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्मधावते माहेश्वरे त्रिशूलेन तथा चक्रेण वैष्णवे दैत्यांजघान कौमारे तथा शक्त्यातिकोपना माहेश्वरे त्रिशूलेन तथा चक्रेण वैष्णवे दैत्यांजघान कौमारे तथा शक्त्यातिकोपना ऐन्द्रे कुलिशपातेन शतशो दैत्यदानवः पेतुर्विदारितः पृथिव्यां रुधिरोगप्रवर्षिणः ऐन्द्रे कुलिशपातेन शतशो दैत्यदानवः पेतुर्विदारितः पृथिव्यां रुधिरोगप्रवर्षिणः तोण्डप्रहारविध्वस्ता दंष्टाग्रक्षत वक्षस वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिता तोण्डप्रहार विध्वस्ता दंष्टाग्रक्षत वक्षस वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिता नखैर्विदारितांश्चान्यान् भक्षयन्ते महासुरान् नारसिंहे च चाराजौ नादापूर्णदिगम्बरा नखैर्विदारितांश्चान्यान् भक्षयन्ते महासुरान् नारसिंहे च चाराजौ नादापूर्णदिगम्बरा चण्डट्टहासैरसुरः शिवदूत्यभिदूषितः पेतो पृथिव्यं पतितांश्चाश्च खादात् सा तदा चण्डट्टहासैरसुरः शिवदूत्यभिदूषितः पेतो पृथिव्यं पतितांश्चाश्च खादात् सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकः इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकः पलायनपरान् दृष्ट्वा दैत्यान्मातृगणार्दितान् युद्धुमव्याययौ क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान्मातृगणार्दितान् युद्धुमव्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधेश गदापाणेरिन्द्रशक्त्या महासुरः ततश्चन्द्रेष्वज्रेण रक्तबीजमताडयत् युयुधेश गदापाणेरिन्द्रशक्त्या महासुरः ततश्चन्द्रेष्वज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहुशुश्रावशोणितं समुत्तस्थुस्ततो योदास्तदरूपास्तत्पराक्रमः
कुलिशेनाह तस्याशो बहुशुश्राव शोणितम् समत्तस्तुस्ततो योदस्तद्रूपास्तत्पराक्रमः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातस्तद्वीर्यबलविक्रमः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातस्तद्वीर्यबलविक्रमः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवः समं मात्रेभिरत्युग्र शस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवः समं मात्रेभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषस्ततो जातः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषस्ततो जातः सहस्रशः वैष्णवे समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रे तमसुरेश्वरम् वैष्णवे समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रे तमसुरेश्वरम् वैष्णवे चक्रभिन्नस्य रुधिरस्रावसम्भवै सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरै वैष्णवे चक्रभिन्नस्य रुधिरस्रावसम्भवै सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरै शक्त्या जगानकौमारे वाराहि च तथासिना माहेश्वरे त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघानकौमारे वाराहि च तथासिना माहेश्वरे त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मत्रेह कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मत्रेः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेनाशत स्वसुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेनाशत स्वसुरः तैश्चासुरासिक्सम्भूतैरचुरैः सकलं जगत् व्याप्तमासित्ततो देवा भयमा जग्मुरुत्तमम् तैश्चासुरासिक्सम्भूतैरचुरैः सकलं जगत् व्याप्तमासित्ततो देवा भयमा जग्मुरुत्तमम् तान्विषण्णां सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालें चामुण्डे विस्तीर्णं वदनं कुरु तान्विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालें चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून्महासुरान् रक्तबिन्दुः प्रतिच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून्महासुरान्
रक्तबिन्दुः प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ते चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दत्त्य क्षीणरक्तो गमिष्यते भक्षयन्ते चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दत्त्य क्षीणरक्तो गमिष्यते भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवे शूलेनाभिजगानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवे शूलेनाभिजगानतम् मुखेन काले जगृहे रक्तबीजस्य शोणितं ततो सावाजघानाथ गदया तत्र चण्डिकां मुखेन काले जगृहे रक्तबीजस्य शोणितं ततो सावाजघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्याहतस्य देहत्तु बहु शुश्रावशोणितं न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्याहतस्य देहत्तु बहु शुश्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतेच्छते मुखे समुद्गता येस्य रक्तपातान् महासुराः यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतेच्छते मुखे समुद्गता येस्य रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितं देवे शूलेन वज्रेण बाणेरसिभिर्ष्टिभि तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितं देवे शूलेन वज्रेण बाणेरसिभिर्ष्टिभि जघान रक्तबीजं तं चामुण्डापेत शोणितं सपपातमहि पृष्ठे शस्त्रसङ्घ समाहतः जघान रक्तबीजं तं चामुण्डापेत शोणितं सपपातमहि पृष्ठे शस्त्रसङ्घ समाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुल मवापुस्त्री दशा नृप निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुल मवापुस्त्री दशा नृप तेषं मातृगणो जातो ननर्ता सिंह मदोद्धतः ॐ तेषं मातृगणो जातो ननर्ता सिंह मदोद्धतः ॐ इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवे माहात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः।